This is Gauramani Devi Dasi, and I will share with you the most important verses from Srimad Bhagavad Gita, the Song of God. By learning these verses, we are able to imbibe the message of God within our lives. Dhritarashtra uvacha Dharmakshetre Kurukshetre Samavita Yuyutsavaha Mamaka Pandavascheva Kim Akurvata Sanjaya Karpanya Dosho Pahata Svabhava Prichhami Tvam Dharma Samudhachetaha Yashayasyan Bruhi Tanme Shishyasteham Shadhimam Tvam Prapannam Shri Bhagavan Asochan Anvashochastvam Pragyavadamscha bhashase Gatasun agatasuncha Nanushocanti panditaha Natvevaham jatunasam Natvam neme janadipa Nachaiva na bhavishyama Sarve vayam atah param Dehinosmin yatha dehi Kaumaram yauvanam jara Tatha dehantara praptir Dhirastatra namuhyati Matra sparshastu kaunteya Shitoshna sukha dukkhada Agama payino nityas Tam stitiksha svabharata Najayate mriyate va kadachin Nayam bhutva bhavita vanabhuya Ajo nitya shashvato yam purano Nahanyate hanyamane sharire Avasansi jirnani yatha vihaya Navani grihnati naroparani Tatha sharirani vihaya jirnanya Anyani samyati navani dehi Nainam chindanti shastrani Nainam dahati pavaka Nachainam kledayantyapo Nashoshayati maruta Neha bikramana sosti Pratyavayo na vidyate Svalpamapyasya dharmasya Trayate mahato bhayat Vyavasayatmika buddhi Ekeha kurunandana Bahushakahyanantascha Buddhayo vyavasayinam Bhogaishvarya prasaktanam Taya pahrita chetasam Vyavasayatmika buddhi Samadho na vidhiyate Traigunya vishaya veda Nistraigunya bhavarjuna Nirdvandvo nitya sattvastvo Niryoga kshema atmavan Vishaya vinivartante Niraharasya dehinam Rasa varjam rasopyasya Param drishtva nivartate Dhyayato vishayan punsan Sangastishu pajayate Sangat sanjayate kamat Kamat krodho bijayate
क्रोधाद् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमः, स्मृतिभ्रंशात् बुद्धिनाशो, बुद्धिनाशात् प्रणश्यति। यज्ञर्तत्कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः, तदर्थं कर्म कौन्तेय मुक्तसङ्गसमाचर। यद् यद् आचरति श्रेष्ठस्तत्तत् एवेतरो जनः, स यत् प्रमाणं कुरुते लोकस्तद् अनुवर्तते। प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः, अहङ्कार विमूढात्मा कर्ताहम् इति मन्यते। श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः, महाशनो महापाप्मा विद्येनम् इह वैरिणम्। इमं विवस्वते योगं प्रोक्तवानहमव्ययम्, विवस्वान् मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत्। एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः, सकाले नेह महता योगो नष्ट परन्तप। स एवायं मया तेद्य योग प्रोक्त पुरातन, भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। अजोऽपि सन् अव्ययात्मा भूतानामीश्वरोऽपि सन्, प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत, अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां, धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च मे दिव्यम्, एवं यो वेति तत्त्वतः, त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः। चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः, तस्य कर्तारमपि मां विद्य कर्तारमव्ययम्। तद्विधि प्रणिपातेन परिप्रश्नेन सेवया, उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि, शुनि चैव श्वपाकी च पंडिता समदर्शिना। भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं, सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। योगिनामपि सर्वेषां मद्गतेन अन्तरात्मना, श्रद्धावान् भजते यो मां स मे युक्ततमो मतः। मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये, यततामपि सिद्धानां कश्चिन्मां वेति तत्त्वतः। मत्तः परतरं नान्यत् किञ्चिद् अस्ति धनञ्जय, मयि सर्वम् इदं प्रोतं सूत्रे मणिगणा इव। दैवी एषा गुणमयी मम माया दुरत्यया, मामेव ये प्रपद्यन्ते मायाम् एतां तरन्ति ते। न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमा, माययापहृतज्ञान आसुरं भावमाश्रितः।
चातुर्विधा भजन्ते मां जना सुकृतिर्नोऽर्जुन आर्थो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभा बहूनां जन्मनाम् अन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वम् इति स महात्मा सुदुर्लभः अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं य प्रयाति समद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तम् एवैति कौन्तेय सदा तद्भावभावितः मामुपेत्य पुनर्जन्म दुःखालयं शाश्वतं नाप्नुवन्ति महात्मानं संसिद्धिं परमां गता आब्रह्म भुवनाल्लोका पुनरावर्तिनोऽर्जुन माम् उपेत्य तु कौन्तेय पुनर्जन्म न विद्यते राजविद्या राजगुह्यं पवित्रम् इदम् उत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययं मया ततमिदं सर्वं जगद् अव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः मयाध्यक्षेण प्रकृति सूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मामूढा मानुषीं तनुमाश्रिता परं भावमजानन्तो मम भूतमहेश्वरं सततं कीर्तयन्तो मां यतन्तश्च दृढव्रता नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते अनन्यश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेम वहाम्यहं पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयाच्छति तदहं भक्त्युपाहृतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् अपि चेत् सुदुराचारो भजते मामनन्यभाक् साधुरेव समन्तव्य सम्यग् व्यवसितो हि सः मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः अहं सर्वस्य प्रभवो मत् सर्वं प्रवर्तते इति मत्वा भजन्ति मां बुधा भावसमन्विता मच्चिता मद्गतः प्राणा बोधयन्त परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयन्ति ते तेषामेवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयामि आत्मभावस्थो ज्ञानदीपेन भास्वतः मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ममैवांसो जीवलोके जीवभूत सनातन मनःशस्त्राणि इन्द्रियाणि
प्रकृतिस्थानि कर्षति सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृत् वेद इदेव चाहम् ब्रह्मभूत प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु वेदेषु मद्भक्तिं लभते परां मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजानी प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः यत्र योगीश्वर कृष्ण यत्र पार्थो धनुर्धर तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम. And so we come to the end of the recitation of the most important shlokas of Srimad Bhagavad Gita, the Song of God. Thank you all for listening.